विष्णु सहस्रनाम महाभारत के अनुशासन पर्व में है। भीष्म पितामह ने युधिष्ठिर के सामने इसका पाठ दिया। इस स्तोत्र में वेद काल से लेकर पुराण काल तक ईश्वर के लिए जितने भी नाम का उपयोग हुआ है उनका संकलन है। विष्णु सहस्रनाम में शिव के नामों को भी विष्णु का पर्याय मान लिया गया है। लोकमान्य तिलक इसे भक्तिकोश कहते थे। भक्तगण आज भी इस स्तोत्र का नियमित पाठ करते हैं। ओम नमो भगवते वासुदेवाय। ओम विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहो वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पर्धा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतकृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिकबुधामो पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मो विश्वरेता प्रजाभवः अहः संवत्सरो व्याधः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमनः सत्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिश्विश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंशः चतुर्भुजः नाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघश्रुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्वो दुरात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमानवेयात्मा महादृदृक् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्बलिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्याः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्य ग्रीवाचस्पतिरुदारधीः अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपाद आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतसाधुर्जन्धुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुरिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वः वृषोदरः
वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपशिविष्टप्रकाशनः ओजस्तेजोद्युतिरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुष्यशबिन्दुस्वरेश्वरः औषधम् जगतस्तेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृतान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजितो इष्टो विशिष्टशिष्टेष्टशिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीयः अच्युतः प्रजितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्धधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलश्चतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृतो महर्षिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलश्चरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः इक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् विदारणः उद्भवः क्षोणो देवश्रीगर्भः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भश्शत्रुघ्नो व्याप्तो वायुधरोक्षयः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्थाणो प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयोगो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहः यज्ञो महीज्यश्चो कृतस्तत्रं सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सूक्ष्मः सुघोषः सुगतः सुहृतो मनोहरोचितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृतो वत्सरो वत्सरो वत्सीरत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदतक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवस्तिनेमिः सत्त्वस्थसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्गोप्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतवः सोमः पुरुहित् पुरुषोत्तमः विनयो जयस्तरन्धो दाशारः सात्विकापतिः जीवो जीवितासाक्षी मुकुन्दो मितविक्रमः अम्भो विजयनन्तात्मा महोदधिशयोऽन्तरः अजो महारः स्वाभाव्यो निदामितरप्रमोदः आनन्दो नन्दो नन्दः सत्यधर्मः त्रिविक्रमः महर्षिः कविराचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तर्गतो महावराहो गोविन्दस्पृशेण कनकाङ्गदी कुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृश्यङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगानन्दी वनमादिहरायुधः आदित्यो ज्योतिरादित्यश्रेष्ठोर्गतिसत्तमः सुषन्वाखण्डपरशुरदारुणो द्रविणप्रदः दिविस्पृक्सर्वदृग्व्यासो वाचस्पतिर्यो यः त्रिसामासामगस्तामो निर्वाणम् भेषजम् विषभो सन्न्यासकृच्छमश्चान्तो निष्ठाजातिपरायणम् शुभाङ्गश्चान्तः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः
अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्सवक्षा श्रीवास श्रीमति श्रीमताम्बरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरश्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्णः सर्वदश्चक्षुर्नीधश्चास्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्जः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कारणे वीरश्चौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः कामदेव कामपादः कामीकान्तः कृतागमः अनिर्देश्यविष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिनामयः मनोजवस्तीर्थकरो वसुवेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुनाभिः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यश्रेष्ठः सन्निवासस्मयामः भूतावासो वासुदेवः सर्वासु निलयो नरः दर्पः दर्पदो दृप्तो दुर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तश्रतमूर्तिश्रदाननः एकोनैकस्वः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गजी वीरः विषमशून्यो धृताशीरजलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधयो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपाद समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुरोचनः अर्को वाचसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महारथो महाभरतो महाभूतो महागीः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यक्रोधो दुम्बरोश्चत्तश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तयुगः सप्तविधाः सप्तवाहनः अमूर्तिरनवोषिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृतस्थूलो गुणवृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविर्विलोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुभोक्ता सुहृदो निग्रजोग्रहः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्तिरः स्वस्तिकृस्वस्ति स्वस्तिभुः स्वस्तिरक्षणः अरौद्रः कुण्डलीचक्री विक्रम्योषितशासनः शब्दादिकः शब्दशः श्रीजिरः शर्वरीकरः अक्रूरः केशरो दक्षो दक्षिणः क्षम्याम्बरः विद्वत्तमो वीतवयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्यः पुण्यो दुःस्वप्ननाशनः
वीरः रक्षणस्तन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्याधिशोजितः अनादिर्भूर्भो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः स प्रजागरः ऊर्ध्वगः सत्पदाचारः प्राणदः प्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरादिगः ऊर्ध्वस्वस्तरुस्तारस्तपिता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृति यज्ञी यज्ञभुवि यज्ञसाधनः यज्ञान्तकृति यज्ञकुल्यो मन्नमन्नादेव च आत्मयो निष्वयं जातो वैखानः सामगायनः देवकी नन्दनस्रष्टाक्षिलीश पापनाशनः शङ्खबृन्दकीशक्लीशाङ्गलन्वाकदाधरः तथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः। वीरेंद्र साथ कैलाश हुमारेंदा शिव शंकर शंभु भोलेनाथ कैलाश हुमारेंदा शिव शंकर शंभु भोलेनाथ संग मगोरा पार्वती नंदी भगत वीरेंद्र साथ संग मगोरा पार्वती नंदी भगत वीरेंद्र साथ दानव अरब्यब तोमा जब हुए समोदर मंथन सभी रत्नों को हुएनी बंटवारो बिना कोई अनबन दानव अरब्यब तोमा जब हुए समोदर मंथन सभी रत्नों को हुएनी बंटवारो बिना कोई अनबन कालकूट विष निकले तब घोर पड़ी गे संकट कालकूट विष निकले तब घोर पड़ी गे संकट शिव शंकर को सुमिरन कर शिव शंकर वेनी परगट शिव शंकर को सुमिरन कर शिव शंकर वेनी परगट कालकूट विष पीने कालकूट विष पीने कर दानव जब तो को उद्धार नीलकंठ को नाम पड़े नीलकंठ की जय जयकार नीलकंठ को नाम पड़े नीलकंठ की जय जयकार नीलकंठ को नाम पड़े नीलकंठ की जय जयकार नीलकंठ को नाम पड़े नीलकंठ की जय जयकार
कर शिव की घोर तपस्या। भस्म कंगन बर मांगे पड़े संकट घोर समस्या। भस्मासुर दैतन भी कर शिव की घोर तपस्या। भस्म कंगन बर मांगे पड़े संकट घोर समस्या। शिव तै भस्म करण की जब भस्मासुर ने ठहराले। शिव तै भस्म करण की जब भस्मासुर ने ठहराले। छली बाली विष्णु भगवानन तिरिया रूप धर्याले। छली बाली विष्णु भगवानन तिरिया रूप धर्याले। भस्म होए भस्मासुर